आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् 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 आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्
आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्
आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्
आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामानर्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् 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 आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्
पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं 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 पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं
सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम्
पञ्चवक्त्रं आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् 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 आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं
बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् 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 बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं
त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्
आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् आञ्जनेयं पञ्चवक्त्रं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं